शिवप्रोक्तं गणेशस्तोत्रम्। तत्तेऽहं सम्प्रवक्ष्यामि स्तोत्रं तद्विघ्नमर्दनम्। कपर्दिनो महादेवी सावधानावधारय। ॐ नमो विघ्नराजाय नमस्तेस्तु कपर्दिने। नमो महोग्रनष्ट्राय प्रभासक्षेत्रवासिने। कपर्दिनं नमस्कृत्य यात्रा निर्विघ्नहेतवे। स्तोष्येऽहं विघ्नराजानं सिद्धिबुद्धिप्रियं शुभं। महागणपतिं शूरमजितं जयवर्धनम्। एकदन्तं च द्विदन्तं चतुर्दन्तं चतुर्भुजं। त्र्यक्षं च शूलहस्तं च रक्तनेत्रं वरप्रदम्। अजेयं शङ्कुकर्णं च प्रचण्डं दण्डनायकम्। आयस्कदण्डिनं चैव हुतवक्त्रं हुतप्रियम्। अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां। तं नमामि गणाध्यक्षं भीममुग्रमुमासुतं। मदवन्तं विरूपाक्षमिभवक्त्रसमप्रभं। ध्रुवं च निश्चलं शान्तं तं नमामि विनायकम्। त्वया पूर्वेण वपुषा देवानां कार्यसिद्धये। गजरूपं समास्थाय त्रासिताः सर्वदा नवाः। ऋषीणां देवतानां च नायकत्वं प्रकाशितम्। इति स्तुतः सुरैरग्रे पूज्यसे त्वं भवात्मजं। त्वामाराध्य गणाध्यक्षमिभवक्त्रसमप्रभं। ध्रुवं च निश्चलं शान्तं परितं विजयश्रिया। कार्यार्थं रक्तकुसुमैरक्तचन्दनवारिभिः। रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयेत्तु यः। एककालं द्विकालं वा नियतो नियताशनः। राजानं राजपुत्रं वा राजमन्त्रिणमेव च। राज्यं वा सर्वविघ्नेशो वशे कुर्यात् सराष्ट्रकम्। यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं स तत्फलमवाप्नोति स्मृत्वा देवं विनायकम्। विषमं न भवेत्तस्य न स गच्छेत् पराभवं। न च विघ्नं भवेत्तस्य जनो जातिस्मरो भवेत्। य इदं पठति स्तोत्रं षड्भिर्मासैर्वरं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। प्रसादाद्दर्शनं याति तस्य सोमेश्वरः प्रभुः। कपर्दाकारमुदरं यतोऽस्य समुदाहृतं। ततोऽस्य नाम जानीह कपर्दीति महात्मनः। शिवप्रोक्तं गणेशस्तोत्रं सम्पूर्णम्। एकदन्तशरणागतिस्तोत्रम्। श्रीगणेशाय नमः। देवर्षयऊचुः। सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्यबोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं। हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं। सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां। स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं। तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं। भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै। समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम्। अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं। सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव। सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपम्। विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन। बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यम्। धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै। भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः। त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः। स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यम्। यदाज्ञया शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः। यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः। यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कास्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोऽस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच। एवं स्तुत्वा गणेशानं देवाः सुमनयः प्रभुं तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः। सतानुवाच प्रेतात्मा देवर्षीणाम् अस्तवेन वै। एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच। स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल। वरदम्भो वृणुतवो दास्यामि मनसेप्सितं। भवत्कृतं मदेयं यत् स्तोत्रं प्रतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकम्। गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवम्। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम्। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम्। 21वारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। श्रीमुद्गलपुराणे एकदन्तशरणागतिस्तोत्रं सम्पूर्णम्। श्रीऋणमोचन महागणपतिस्तोत्रम्। विनियोगः। अस्य श्रीऋणमोचन महागणपतिस्तोत्रस्य शुक्राचार्य ऋषिः, अनुष्टुप् छन्दः, श्रीऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूर्मगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्ववृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। शिवप्रोक्तं गणेशस्तोत्रं तत्तेऽहं सम्प्रवक्ष्यामि स्तोत्रं तद्विघ्नमर्दनं। कपर्दिनो महादेवी सावधानावधारय। ॐ नमो विघ्नराजाय नमस्तेस्तु कपर्दिने। नमो महोग्रनष्ट्राय प्रभासक्षेत्रवासिने। कपर्दिनं नमस्कृत्य यात्रा निर्विघ्नहेतवे। स्तोष्येऽहं विघ्नराजानं सिद्धिबुद्धिप्रियं शुभं। महागणपतिं शूरमजितं जयवर्धनम्। एकदन्तं च द्विदन्तं चतुर्दन्तं चतुर्भुजं त्र्यक्षं च शूलहस्तं च रक्तनेत्रं वरप्रदम्। अजेयं शङ्कुकर्णं च प्रचण्डं दण्डनायकम्। आयस्कदण्डिनं चैव हुतवक्त्रं हुतप्रियम्। अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रमुमासुतं। मदवन्तं विरूपाक्षमिभवक्त्रसमप्रभं ध्रुवं च निश्चलं शान्तं तं नमामि विनायकम्। त्वया पूर्वेण वपुषा देवानां कार्यसिद्धये। गजरूपं समास्थाय त्रासिताः सर्वदा नवाः। ऋषीणां देवतानां च नायकत्वं प्रकाशितम्। इति स्तुतः सुरैरग्रे पूज्यसे त्वं भवात्मजं। त्वामाराध्य गणाध्यक्षमिभवक्त्रसमप्रभं। ध्रुवं च निश्चलं शान्तं परितं विजयश्रिया। कार्यार्थं रक्तकुसुमैरक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयेत्तु यः। एककालं द्विकालं वा नियतो नियताशनः। राजानं राजपुत्रं वा राजमन्त्रिणमेव च। राज्यं वा सर्वविघ्नेशो वशीकुर्यात् सराष्ट्रकम्। यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं स तत्फलमवाप्नोति स्मृत्वा देवं विनायकम्। विषमं न भवेत्तस्य न स गच्छेत्पराभवं। न च विघ्नं भवेत्तस्य जनो जातिस्मरो भवेत्। य इदं पठति स्तोत्रं षड्भिर्मासैर्वरं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। प्रसादाद्दर्शनं याति तस्य सोमेश्वरः प्रभुः। कपर्दाकारमुदरं यतोऽस्य समुदाहृतं। ततोऽस्य नाम जानीह कपर्दीति महात्मनः। शिवप्रोक्तं गणेशस्तोत्रं सम्पूर्णम्। एकदन्तशरणागतिस्तोत्रम्। श्रीगणेशाय नमः। देवर्षयऊचुः। सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्यबोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं। हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं। सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां। स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं। तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं। भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै। समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं। अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं। सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव। सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं। विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन। बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यम्। धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खे वै। भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः। त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः। स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यम्। यदाज्ञया शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः। यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः। यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कास्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच। एवं स्तुत्वा गणेशानं देवाः सुमनयः प्रभुं तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः। सतानुवाच प्रेतात्मा देवर्षीणाम् अस्तवेन वै। एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच। स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल। वरदम्भो वृणुतवो दास्यामि मनसेप्सितं। भवत्कृतं मदेयं यत् स्तोत्रं प्रतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवम्। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम्। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम्। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। श्रीमुद्गलपुराणे एकदन्तशरणागतिस्तोत्रं सम्पूर्णम्। श्रीऋणमोचन महागणपतिस्तोत्रम्। विनियोगः। अस्य श्रीऋणमोचन महागणपतिस्तोत्रस्य शुक्राचार्य ऋषिः, अनुष्टुप् छन्दः, श्रीऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः। क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं। दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं। ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तम् एकं ब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं। महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं। कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं। रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं। पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूर्मगन्धानुलेपनं। होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं। चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्वव्रीणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः। षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। शिवप्रोक्तं गणेशस्तोत्रं तत्तेऽहं सम्प्रवक्ष्यामि स्तोत्रं तद्विघ्नमर्दनं। कपर्दिनो महादेवी सावधानावधारय। ॐ नमो विघ्नराजाय नमस्तेस्तु कपर्दिने। नमो महोग्रनष्ट्राय प्रभासक्षेत्रवासिने। कपर्दिनं नमस्कृत्य यात्रा निर्विघ्नहेतवे। स्तोष्येऽहं विघ्नराजानं सिद्धिबुद्धिप्रियं शुभं। महागणपतिं शूरमजितं जयवर्धनम्। एकदन्तं च द्विदन्तं चतुर्दन्तं चतुर्भुजं। त्र्यक्षं च शूलहस्तं च रक्तनेत्रं वरप्रदम्। अजेयं शङ्कुकर्णं च प्रचण्डं दण्डनायकम्। आयस्कदण्डिनं चैव हुतवक्त्रं हुतप्रियम्। अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां। तं नमामि गणाध्यक्षं भीममुग्रमुमासुतं। मदवन्तं विरूपाक्षमिभवक्त्रसमप्रभं। ध्रुवं च निश्चलं शान्तं तं नमामि विनायकम्। त्वया पूर्वेण वपुषा देवानां कार्यसिद्धये। गजरूपं समास्थाय त्रासिताः सर्वदा नवाः। ऋषीणां देवतानां च नायकत्वं प्रकाशितम्। इति स्तुतः सुरैरग्रे पूज्यसे त्वं भवात्मजं। त्वामाराध्य गणाध्यक्षमिभवक्त्रसमप्रभं। ध्रुवं च निश्चलं शान्तं परितं विजयश्रिया। कार्यार्थं रक्तकुसुमैरक्तचन्दनवारिभिः। रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयेत्तु यः। एककालं द्विकालं वा नियतो नियताशनः। राजानं राजपुत्रं वा राजमन्त्रिणमेव च। राज्यं वा सर्वविघ्नेशो वशीकुर्यात् स राष्ट्रकम्। यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं। स तत्फलमवाप्नोति स्मृत्वा देवं विनायकम्। विषमं न भवेत्तस्य न स गच्छेत्पराभवं। न च विघ्नं भवेत्तस्य जनो जातिस्मरो भवेत्। य इदं पठति स्तोत्रं षड्भिर्मासैर्वरं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। प्रसादाद्दर्शनं याति तस्य सोमेश्वरः प्रभुः। कपर्दाकारमुदरं यतोऽस्य समुदाहृतं ततोऽस्य नाम जानीह कपर्दीति महात्मनः। शिवप्रोक्तं गणेशस्तोत्रं सम्पूर्णम्। एकदन्तशरणागतिस्तोत्रम्। श्रीगणेशाय नमः। देवर्षयऊचुः सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खे वै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः। यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः। यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कास्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोऽस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच। एवं स्तुत्वा गणेशानं देवाः सुमनयः प्रभुं तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः। सतानुवाच प्रेतात्मा देवर्षीणाम् अस्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच। स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल। वरदम्भो वृणुतवो दास्यामि मनसेप्सितं भवत्कृतं मदेयं यत् स्तोत्रं प्रतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकम् गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवम्। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम्। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम्। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। श्रीमुद्गलपुराणे एकदन्तशरणागतिस्तोत्रं सम्पूर्णम्। श्रीऋणमोचन महागणपतिस्तोत्रं विनियोगः। अस्य श्रीऋणमोचन महागणपतिस्तोत्रस्य शुक्राचार्य ऋषिः, अनुष्टुप् छन्दः, श्रीऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनम्। पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूर्मगन्धानुलेपनम्। होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं। चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्ववृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः। षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। शिवप्रोक्तं गणेशस्तोत्रम्। तत्तेऽहं सम्प्रवक्ष्यामि स्तोत्रं तद्विघ्नमर्दनम्। कपर्दिनो महादेवी सावधानावधारय। ॐ नमो विघ्नराजाय नमस्तेस्तु कपर्दिने। नमो महोग्रनष्ट्राय प्रभासक्षेत्रवासिने। कपर्दिनं नमस्कृत्य यात्रा निर्विघ्नहेतवे। स्तोष्येऽहं विघ्नराजानं सिद्धिबुद्धिप्रियं शुभं। महागणपतिं शूरमजितं जयवर्धनम्। एकदन्तं च द्विदन्तं चतुर्दन्तं चतुर्भुजं। त्र्यक्षं च शूलहस्तं च रक्तनेत्रं वरप्रदम्। अजेयं शङ्कुकर्णं च प्रचण्डं दण्डनायकम्। आयस्कदण्डिनं चैव हुतवक्त्रं हुतप्रियम्। अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां। तं नमामि गणाध्यक्षं भीममुग्रमुमासुतं। मदवन्तं विरूपाक्षमिभवक्त्रसमप्रभं। ध्रुवं च निश्चलं शान्तं तं नमामि विनायकम्। त्वया पूर्वेण वपुषा देवानां कार्यसिद्धये। गजरूपं समास्थाय त्रासिताः सर्वदा नवाः। ऋषीणां देवतानां च नायकत्वं प्रकाशितम्। इति स्तुतः सुरैरग्रे पूज्यसे त्वं भवात्मजं। त्वामाराध्य गणाध्यक्षमिभवक्त्रसमप्रभं। ध्रुवं च निश्चलं शान्तं परितं विजयश्रिया। कार्यार्थं रक्तकुसुमैरक्तचन्दनवारिभिः। रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयेत्तु यः। एककालं द्विकालं वा नियतो नियताशनः। राजानं राजपुत्रं वा राजमन्त्रिणमेव च। राज्यं वा सर्वविघ्नेशो वशीकुर्यात् सराष्ट्रकम्। यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं। स तत्फलमवाप्नोति स्मृत्वा देवं विनायकम्। विषमं न भवेत्तस्य न स गच्छेत्पराभवं। न च विघ्नं भवेत्तस्य जनो जातिस्मरो भवेत्। य इदं पठति स्तोत्रं षड्भिर्मासैर्वरं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। प्रसादाद्दर्शनं याति तस्य सोमेश्वरः प्रभुः। कपर्दाकारमुदरं यतोऽस्य समुदाहृतं। ततोऽस्य नाम जानीह कपर्दीति महात्मनः। शिवप्रोक्तं गणेशस्तोत्रं सम्पूर्णम्। एकदन्तशरणागतिस्तोत्रम्। श्रीगणेशाय नमः। देवर्षयऊचुः। सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्यबोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं। हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं। सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां। स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खे वै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कास्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोऽस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः सुमनयः प्रभुं तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः। सतानुवाच प्रेतात्मा देवर्षीणाम् अस्तवेन वै। एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल। वरदम्भो वृणुतवो दास्यामि मनसेप्सितं भवत्कृतं मदेयं यत् स्तोत्रं प्रतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकम्। गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवम्। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम्। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम्। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। श्रीमुद्गलपुराणे एकदन्तशरणागतिस्तोत्रं सम्पूर्णम्। श्रीऋणमोचन महागणपतिस्तोत्रम्। विनियोगः। अस्य श्रीऋणमोचन महागणपतिस्तोत्रस्य शुक्राचार्य ऋषिः, अनुष्टुप् छन्दः, श्रीऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूर्मगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्ववृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। शिवप्रोक्तं गणेशस्तोत्रं तत्तेऽहं सम्प्रवक्ष्यामि स्तोत्रं तद्विघ्नमर्दनं। कपर्दिनो महादेवी सावधानावधारय। ॐ नमो विघ्नराजाय नमस्तेस्तु कपर्दिने। नमो महोग्रनष्ट्राय प्रभासक्षेत्रवासिने। कपर्दिनं नमस्कृत्य यात्रा निर्विघ्नहेतवे। स्तोष्येऽहं विघ्नराजानं सिद्धिबुद्धिप्रियं शुभम्। महागणपतिं शूरमजितं जयवर्धनम्। एकदन्तं च द्विदन्तं चतुर्दन्तं चतुर्भुजं त्र्यक्षं च शूलहस्तं च रक्तनेत्रं वरप्रदम्। अजेयं शङ्कुकर्णं च प्रचण्डं दण्डनायकम्। आयस्कदण्डिनं चैव हुतवक्त्रं हुतप्रियम्। अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रमुमासुतं। मदवन्तं विरूपाक्षमिभवक्त्रसमप्रभं ध्रुवं च निश्चलं शान्तं तं नमामि विनायकम्। त्वया पूर्वेण वपुषा देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदा नवाः। ऋषीणां देवतानां च नायकत्वं प्रकाशितम्। इति स्तुतः सुरैरग्रे पूज्यसे त्वं भवात्मजं त्वामाराध्य गणाध्यक्षमिभवक्त्रसमप्रभं ध्रुवं च निश्चलं शान्तं परितं विजयश्रिया। कार्यार्थं रक्तकुसुमैरक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयेत्तु यः। एककालं द्विकालं वा नियतो नियताशनः राजानं राजपुत्रं वा राजमन्त्रिणमेव च। राज्यं वा सर्वविघ्नेशो वशे कुर्यात् सराष्ट्रकम्। यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं स तत्फलमवाप्नोति स्मृत्वा देवं विनायकम्। विषमं न भवेत्तस्य न स गच्छेत्पराभवं न च विघ्नं भवेत्तस्य जनो जातिस्मरो भवेत्। य इदं पठति स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। प्रसादाद्दर्शनं याति तस्य सोमेश्वरः प्रभुः। कपर्दाकारमुदरं यतोऽस्य समुदाहृतं ततोऽस्य नाम जानीह कपर्दीति महात्मनः। शिवप्रोक्तं गणेशस्तोत्रं सम्पूर्णम्। एकदन्तशरणागतिस्तोत्रम्। श्रीगणेशाय नमः। देवर्षयऊचुः सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्यबोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूतस्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव। सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपम्। विभिन्नजाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन। बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यम्। धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खे वै। भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः। त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः। स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यम्। यदाज्ञया शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः। यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः। यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कास्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोऽस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच। एवं स्तुत्वा गणेशानं देवाः सुमनयः प्रभुं तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः। सतानुवाच प्रेतात्मा देवर्षीणाम् अस्तवेन वै। एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच। स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल। वरदम्भो वृणुतवो दास्यामि मनसेप्सितं। भवत्कृतं मदेयं यत् स्तोत्रं प्रतिप्रदं च तत्। भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं। गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवम्। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम्। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत्। पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम्। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। श्रीमुद्गलपुराणे एकदन्तशरणागतिस्तोत्रं सम्पूर्णम्। श्रीऋणमोचन महागणपतिस्तोत्रम्। विनियोगः। अस्य श्रीऋणमोचन महागणपतिस्तोत्रस्य शुक्राचार्य ऋषिः, अनुष्टुप् छन्दः, श्रीऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूर्मगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्ववृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति।